मरुतां सुम्नमेतु मा नः सूर्यस्य संदृशो युयोधाः। अभि नो वीरो अर्वति क्षमेत प्र जायेमहि रुद्र प्रजाभिः। त्वादत्तेभी रुद्र शंतमेभिः शतं हिमा अशीय भेषजेभिः। व्यस्मद्द्वेषो वितरं व्यंहो व्यमीवाश्चातयस्वा विषूचीः। श्रेष्ठो जातस्य रुद्र श्रियासि तवस्तमस्तवसां वज्रबाहो। पर्षेणः पारमंहसः स्वस्ति विश्वा अभीतीरपसो युयोधि। मा त्वा रुद्रचक्रधामानमोभिर्मा दुष्टूतीर्षभवासहूति। उन्नो वीराँ अर्पय भेषजेभिर्भिषक्तमन्त्वा भिषजां शृणोमि। हवीमभिर्हवतेजो हविर्भिरवस्तोमेभिरुद्रं देशीय। ऋदोदरः सुभवो मानो अस्यै बभ्रः सुषिप्रो वीरधन्मनायै। उन्माममन्दवृषभो मरुत्वान् पक्षीयसा वयसा नाधमानम्। घृणीवच्छायामनपासीयाविवासेयं रुद्रस्य सुम्नम्। क्वा अस्य ते रुद्रमृळया गुर्हस्तो यो अस्ति भेषजो जलाषः। अपभर्तारपसो दैव्यस्याभीनुमा वृषभचक्षमीधाः। प्रबभ्रवे वृषभाजस्विदीचे महो महीं सुष्टुतिमीरयामि। नमस्याकल्मलीकिनं नमोभिर्गृणीमसि त्वेषं रुद्रस्य नाम। स्थिरेभिरङ्गैः पुरुरूपमुग्रो बभ्रः शुक्रेभिः पिपिशे हिरण्यैः। ईशानादस्य भुवनस्य भूरेर्न वावूयोषद्रुद्रादसूर्यम्। अर्हन् बिभर्षिसायकानि धन्वार्हन् निष्टं यजतं विश्वरूपम्। अर्हन् निदन्तयसे विश्वमभ्वं न वावोजीयो रुद्रत्वदस्ति। स्तुहि श्रुतं कर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रम्। मृळाजरित्रे रुद्रस्तवानोऽन्यन्ते अस्मन्निवापन्तु सेनाः। कुमारश्चित्पितरं वन्दमानं प्रतीनानामरुद्रोपयन्तम्। भूरेर्धातारं सत्पतिं गृणीषे स्तुतस्तम्भे भेषजारास्यस्मे। यावो भेषजामरुतः शुचीनियासन्तमावृषणो यामयोभु। यानिमरुरवेणीता पिता नस्ता सञ्चयोश्च रुद्रस्य वस्मि। हरिणो हेति रुद्रस्य वृद्ध्या परित्वेषस्य दुर्मतिर्महीगात्। अवस्थिरामघवद्भ्यस्तनुष्वमेद्भस्तोकायतनयाय मृळ। ये वा बभ्रो वृषभजे गिता न यथा देवलघृणीषेण हंसि।